राघवेन्द्रार्य वामहं शरणं गतः आयुरारोग्यमैश्वर्यं दत्त्वा त्वं रक्ष रक्ष माम् ॐ क्षमा सुरेन्द्रान् महामो स्वपादवत्तपापान्तिवे दृष्टिभद्रान् महामो हरिपादवत्मनिषेवणारब्ध सर्वनम्बरेन् महामो देवस्वभा सीतावती श्रीमोदानप्रणया सीतावती श्री मोदानप्रीत्यर्थं पुत्राभिमेन तज्जगदार उल्लातानां सुजनित श्रीपादानां तथा औतमोदरोद्भवानां श्रीराजगिरियाचार्याणां सर्वमानां सर्ववाराणां शमितविजयानां वैष्णव दत्तं तथा महामो सर्वविद्या प्रवीणान् महामो दयादाक्षिण्य वैराग्यादिशान्येन महामो रामपादाम्बुजादत्तान् महामो रामदासपदादत्तान् महामो रामकथा संतान महामो दुर्वादिद्वान्तरवेन् महामो వైష్ణవేందీవరేందవేన్ మహా అర్చన జరుగుతుంది అందరూ ప్రార్థన చేసుకోవాలి मुकोऽपि यत्प्रसादेन मुकुन्दशयनायते राजराजाय ब्राह्मणीराम्याः एतेषां सकुटुम्बानां महामो सुखदेर्यशालिने महामो दुष्टग्रहनिग्रहत्रे महामो दुस्तीर्णो दूरीकृतानि षट्वर्गान् महामो भ्रान्तिवेषविदूरान् महामो सर्वपण्डितसम्मतान् महामो अनन्तवृन्दावननिलयान् महामो स्वप्नवान्यार्थकर्त्रेन् महामो यथार्थवचनान् महामो सर्वगुणसमृद्धनान् महामो अनाद्यविच्छिन्नगुरुपरम्पदोपदेशलब्धवत्कर्त्रेन् महामो धृतसर्वदृजान् महामो राजा रसदूर्ध्वं प्रान् महामो गात्रदुतविष्णुधरान् महामो सर्वसज्जनवन्दितान् महामो मायी कर्मन्दिवनवर्तकान् महामो पश्याम्यहः दक्षिणं पादमे निशं ददामि सजं पादमलाट्यमर्पयामि पूर्वमन्यमपरमन्नापपादावकामे सावृत्ति आपपादावलेन्दे विशलिन्दं निर्जहन्तु मे मुकोऽपित् प्रसादेन दादे अदव्यादानीते एकदा ब्रह्मणमुपहरति एकदैवैनमान आयुस्तेजो ददाति पूज्याय राघवेन्द्राय सत्यधर्मरताय भजतां कल्पवृक्षाय नमतां कामधेनवे पादपूजने भगवान् श्रीमद्राघवेन्द्रवार्पणे प्रणतकला सीतावती श्रीमन्नारायण प्रीतां लीलोदभूत्वा आर्यानुवर्तिने नमः निरस्तदोषान् नमः निरवध्यवेशान् नमः प्रत्यर्थिमोकत्वनिदानभाषान् नमः यमनियमासनप्राणायाम प्रत्याहारध्यानधारणसमाधिष्ठाङ्गयोगानुष्ठाने ताग्रेसरान् नमः सदोपादिहनुमते नमः पञ्चवेदप्रत्यक्षस्थापकान् नमः कुष्ठादिरोगनाम परमहंसवयोराधकाचार्यान् नमः समग्रटीकाव्याख्याकर्त्रे नमः चंद्रिका प्रकाशकं वृंदावनान्तर्गतान् नमः चतुरूपाश्रयान् नमः सर्वपूज्यान् नमः तर्कताण्डव व्याख्याकर्त्रे नमः वसुदेवदलप्रतिमान् नमः कोविदेशान् नमः प्रत्यक्षरार्थप्रकाशकान् नमः शैवभाषण्डध्वान्तभास्करान् नमः